सन्तानप्राप्तिकी ऋणविमुक्तिकी ज्ञानसिद्धिकि श्रीसुब्रह्मण्येश्वर अष्टोत्तरशतनामावलिः सुब्रह्मण्यं सुब्रह्मण्यं षण्मुखनादा सुब्रह्मण्यं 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 शङ्करपुत्रा सुब्रह्मण्यं ॐ स्कन्दाय नमः ॐ गुहाय नमः ॐ षण्मुखाय नमः ॐ ॐलनेत्रसुताय नमः ॐ प्रभवे नमः ॐ पिङ्गलाय नमः ॐ कृत्तिकासूनवे नमः ॐ सिकिवाहाय नमः ॐ द्विषड्भुजाय नमः ॐ द्विषन्नेत्राय नमः ॐ शक्तिधराय नमः ं पिसिताशप्रभञ्जनाय नमः ॐ तारकासुरसंहारिणे नमः ॐ रक्षोबलविमर्दनाय नमः वों मत्ताय नमः वों प्रमत्ताय नमः वों उन्मत्ताय नमः वों सुरसैन्यसुरक्षकाय नमः ॐ देवसेनापतये नमः ॐ प्राज्ञाय नमः ॐ कृपालवे नमः ॐ भक्तवत्सलाय नमः ॐ वुमासुताय नमः ॐ शक्तिधराय नमः ॐ कुमाराय नमः ॐ क्रौञ्चदारनाय नमः ॐ सेनान्यै नमः ॐ अग्निजन्मने नमः ॐ विशाखाय नमः ॐ शङ्करात्मजाय नमः ॐ शिवस्वामिने नमः ॐ गुणस्वामिने नमः ॐ सर्वस्वामिने नमः ॐ सनातनाय नमः ॐ अनन्तशक्तये नमः ॐ अक्षोभ्याय नमः ॐ पार्वतीप्रियनन्दनाय नमः ॐ गङ्गासुताय नमः ॐ शरोद्भूताय नमः ॐ आहूताय नमः ॐ पावकात्मजाय नमः ॐ जृम्बाय नमः ॐ प्रजृम्बाय नमः ॐ विजृम्बाय नमः ॐ कमलासनसंस्तुताय नमः ॐ एकवर्णाय नमः ॐ द्विवर्णाय नमः ॐ त्रिवर्णाय नमः ॐ सुमनोहराय नमः ॐ चतुर्वर्णाय नमः ॐ पञ्चवर्णाय नमः ॐ प्रजापतये नमः ॐ अहर्पतये नमः अग्निगर्भाय नमः ॐ शमीगर्भाय नमः ॐ विश्वरेतसे नमः ॐ सुरारिज्ञे नमः ॐ हरिद्वर्णाय नमः ॐ शुभकराय नमः ॐ वटवे नमः ॐ वटुवेषभृते नमः ॐ पूष्णे नमः ं गभस्तये नमः ॐ गहनाय नमः ॐ चन्द्रवर्णाय नमः ॐ कलाधराय नमः वों मायाधराय नमः ॐ महामायिने नमः ॐ कैवल्याय नमः ॐ शङ्करात्मजाय नमः वों, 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 वों विश्वयोनये नमः त्मने नमः वों तेजोनिदये नमः ॐ अनामयाय नमः वों परमेष्ठिने नमः वों परब्रह्मणे नमः वों वेदगर्भाय नमः वों विराट्सुताय नमः वों पुलिन्दकन्याभद्रे नमः ॐ महासारस्वतावृताय नमः ॐ आश्रिताखिलदात्रे नमः ॐ चोरज्ञाय नमः ॐ रोगनाशनाय नमः ॐ अनन्तमूर्तये नमः ॐ आनन्दाय नमः ॐ श्रिकण्डीकृतकेतनाय नमः ॐ डम्बाय नमः ॐ परमडम्बाय नमः ॐ महाडम्बाय नमः ॐ वृषाकपये नमः ॐ कारणोपात्तदेहाय नमः ॐ कारणातीतविग्रहाय नमः ॐ अनीश्वराय नमः ॐ अमृताय नमः वं प्राणाय नमः वों प्राणायामपरायणाय नमः ॐ विरुद्धहन्त्रे नमः ॐ वीरज्ञाय नमः ॐ रक्तश्यामगलाय नमः ॐ सुब्रह्मण्याय नमः ॐ गुहाय नमः ॐ प्रीताय नमः ॐ ब्रह्मण्याय नमः ॐ ब्राह्मणप्रियाय नमः ॐ वंशवृद्धिकराय नमः ॐ वेदाय नमः ॐ वेद्याय नमः ॐ अक्षयफलप्रदाय नमः